ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ पंचमं दशकं पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्-प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयं नो मृत्युश्च तदामृतं च समभून् नान्हो न रात्रे स्थितिः तत्रैकस्वमशिष्यताः किल परा नन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्धकालविगता वीक्षांसि शिक्षात्मिका बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला द्रष्टुं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रिया माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिताश्च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमूर्तिबहुलं विष्णु भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन् नाद्येन सत्त्वात्मना देवानीन्द्रियमानिनो कृतदिशा वातार्कपाश्यन्श्विनः वग्नीन्द्राच्युतमित्रकान् विदुविधिश्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तात्मसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योम ततः ससर्जितविभो स्पर्शन्ततो मारुतं तस्माद्रूपमतो महोत्थ च सरसं तोयं च गन्धं मही एवं माधव पूर्वपूर्वकलना दाद्याद्यधर्मान्वितं भूदग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्
एते भूतगणा तथेन्द्रियगणा देवाश्च जाताः पृथक् नूषीकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविधसुक्तिभिर्नुतगुणस्तत्त्वान्यमूल्या चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डौ व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराटाह्वयं साहस्रैस्करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामया नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।